జనానాం క్షేమస్థైర్య విజయవీర్య అభయ ఆయు ఆరోగ్య ఐశ్వర్య అభివృద్ధ్యర్థం ధర్మార్థ కామ్యమోక్ష చతుర్విధ ఫలపురుషార్థ సిద్ధ్యర్థం రాజద్వారే సర్వకార్య అనుకూలత సిద్ధ్యర్థం మనోవాంఛత ఫలసిద్ధ్యర్థం ఆరోగ్య దృఢగాత్ర వజ్రశరీరాభివృద్ధ్యర్థం లోకక్షేమార్థం శ్రీ పద్మావతి శ్రీనివాస కృపాకటాక్ష సిద్ధ్యర్థం కళ్యాణ మహోత్సవం ఆచార్య ముఖేన అధ్యకరిష్యే సర్వం శ్రీ లక్ష్మీ వెంకటేశార్పణమస్తు. గోవింద ఓం నమో భగవత్యై సాగరసంభవాయై నమో నమః. శుభోదయం. మంగళాలను ఇచ్చేటువంటి చక్కని శ్రీ క్రోధినామ సంవత్సరం దక్షిణాయనం.
आजवः ब्राह्मणेष्वमृतको हितम् पावमानेत्य सन्तु नः इमं लोकमथो अमम् कामान् समर्थयन्तु नः देवीर्देवैः समावृताः पावमाने स्वस्तिगणीः सुजघाघृतच्युतः ऋषभिः संहृतो रसः ब्राह्मणेष्वमृतको हितम् येन देवा पवित्रेण आत्मानं पुरते सदा तेन सहस्रधारेण पावमान्यः पुनन्दुमा प्राजापत्यं पवित्रम् अरोध्यापकं हिरण्मयम् तेन ब्रह्मविदोभयम् ऊर्ध्वं ब्रह्मपुनीमहे इन्द्रस्तुतीति सह मा पुनातो सोमस्तुत्या वरुणः समीत्स्या यमो राजा प्रवृणाभिं पुनातु मा यादवेदामोच्चयन्या पुनातो भूर्भुवः स्वः तत्संयोरावृणीमहे स्वागयज्ञाय स्वागयज्ञपदये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् तन्नो हस्तस्थिपदे संयतस्पदे ॐ शान्ति शान्ति शान्तिः ॐ सक्षेदं पश्य विधर्तरिदं पश्य नागेदं पश्य यमदिः कनिष्ठा श्रुतं वरिशिष्ठम् अमृताजान्याहुः सूर्यो वरिष्ठो अक्षभिर्विभाति अनुद्या वा पृथिवी देवपुत्रे दीक्षाधितपसो योनिः तपोसि ब्रह्मणो योनिः ब्रह्मासि क्षत्रस्य योनिः क्षात्रामश्रितस्य योनिः कृतमसि भूरारभे श्रद्धां मनसा दीक्षां तपसा विश्वस्य भुवनस्याधिपत्नीं सर्वे कामा यजमानस्य सन्तु पातुं प्राणं मनसान्वारभामहे प्रजापतियो भुवनस्य गोपाः तनो मृत्योस्वागतां पात्रकोहसः योग्यीवाजनामसीमिः इन्द्रशाक्वरकागत्रीं प्रपद्ये शान्ते गुणज्मि इन्द्रशाक्वरतृष्टुभं प्रपद्ये शान्ते गुणज्मि इन्द्रशाक्वरजगतीं प्रपद्ये शान्ते गुणज्मि इन्द्रशाक्वरानुष्टुभं प्रपद्ये शान्ते गुणज्मि इन्द्रशाक्वरपङ्क्तिं प्रपद्ये शान्ते गुणज्मि आहं दीक्षामर्हमृतस्य पत्नीं कागत्रेण छन्दसा ब्रह्मणा च सुजगो सत्येधाजी सत्यमृतेधाजी कृतञ्च मे सत्यं च भूतां ज्योतिरभूवको सुवरगमं सुवर्कल्लोकन्नागस्य पृष्ठं बृध्नस्य विष्टपमगमं पृथिवी दीक्षा तजाकृत्येक्षजा दीक्षितः यजाकृत्येक्षजा दीक्षितः तजा अत्वा दीक्षजा दीक्षयामि अन्तरिक्षं दीक्षा तजा वाजुर्दीक्षजा दीक्षितः तजा वाजुर्दीक्षजा दीक्षितः तजा अत्वा दीक्षजा दीक्षयामि द्यौर्दीक्षा तजादित्यो दीक्षजा दीक्षितः तजादित्यो दीक्षजा दीक्षितः तजा अत्वा दीक्षजा दीक्षयामि दिशो दीक्षा तया चन्द्रमा दीक्षजा दीक्षितः तया चन्द्रमा दीक्षजा दीक्षितः तया आत्मा दीक्षजा दीक्षयामि आपो दीक्षा तया वरुणो राजा दीक्षजा दीक्षितः तया वरुणो राजा दीक्षजा दीक्षितः तया आत्मा दीक्षजा दीक्षयामि वोषसजो दीक्षा तया सोमो राजा दीक्षजा दीक्षितः तया सोमो राजा दीक्षजा दीक्षितः तया आत्मा दीक्षजा दीक्षयामि वाग्दीक्षा तया प्राणो चन्द्रमा दीक्षजः तया प्राणो दीक्षजा दीक्षितः तया आत्मा दीक्षजा दीक्षयामि पृथिवी त्वा दीक्षमाणमनुदीक्षताम्
अंतरिक्षं स्वादीक्षमानमनुदीक्षताम् द्यौस्त्वादीक्षमानमनुदीक्षताम् दिशस्त्वादीक्षमानमनुदीक्षन्ताम् आपस्त्वादीक्षमानमनुदीक्षन्ताम् षोडशगस्त्वादीक्षमानमनुदीक्षन्ताम् वाक्त्वादीक्षमानमनुदीक्षताम् ऋचस्त्वादीक्षमानमनुदीक्षन्ताम् सामानित्वादीक्षमानमनुदीक्षन्ताम् यजोगं शित्वादीक्षमानमनुदीक्षन्ताम् आश्चरात्तिश्च ऋषिश्च वृष्टिश्च ऋषिश्चापतिश्च आपश्चौषधयश्च ऊर्जसोमृता च तास्त्वादीक्षमानमनुदीक्षन्ताम् स्वेदक्षेदक्षपिदेहसीत देवानागौ सुम्नो महतेरनाज स्वागच्छत्मनुवासं विजस्व पिते वैधिसो न वा आशुसेवः शिवो मा शिवमाविशा सत्यं म आत्मा श्रद्धा मे क्षितिः तपो मे प्रतिष्ठा सुविदत्मसूतामादिशो दीक्षगन्तु सत्यमस्मि आहन्वदत्यमदसित्वमेतत् ममासियो नित्यवयोनिरस्मि ममैव संवहौजान्यग्ने पुत्रपित्रे लोकविद्यातवेदः आयुक्वानः सुप्रतीकपुरस्तात् अग्ने स्वाञ्योनिमासीत साध्या अस्मिन् च सत्ये अध्युत्तरस्मिन् विश्वे देवा गजमानस्य सीदता एकमिषे विष्णुस्त्वान्वेतु देवोर्जे विष्णुस्त्वान्वेतु त्रीणि व्रताय विष्णुस्त्वान्वेतु चत्वारि माजो भवाय विष्णुस्त्वान्वेतु पञ्चवसुभ्यो विष्णुस्त्वान्वेतु षड्राजस्पोषाय विष्णुस्त्वान्वेतु सप्तसप्तभ्यो होत्राभ्यो विष्णुस्त्वान्वेतु सखाय सप्तपदा अभूमा सख्यन्ते गमेयम् सख्यात्ते माजोषं सख्यान्मे माजो अष्टाः सासि सुब्रह्मण्ये तस्याहस्ते पृथिवीपादः साधितु ब्रह्मण्ये तस्यास्तेऽन्तरिक्षं पादः साधितु ब्रह्मण्ये तस्यास्ते द्यौः पादः साधितु ब्रह्मण्ये तस्यास्ते दिसपादः परोरजास्ते पञ्चमः पादः सा न एषामोर्जं धुक्ष्वा तेजगिन्द्रजं ब्रह्मवर्चसमन्नाद्यम् इमे त्वापयस्पतिं देवानान्धेनगो सुदुघामनपस्फुरन्तीम् इन्द्रस्सोमं पिबतु क्षेमो अस्तु नः यमान्नराः कृणुत वेदिमेत्य वसुमतीको रुद्रवतीमादित्यवतीं वर्तन्ति वः नाभापृथुजाः यथा जङ्गजमानो नदिश्येत् देवस्य सवितुः सवे चतुष्यखण्डा युवतिष्यपेशाः धृतप्रतीका भुवनस्य मध्ये तस्याग्ं सुवर्णावधियो निविष्टौ तयोर्देवानामधिभागधेयम् अपजन्यं भगन्नुता अपचक्राणि वर्तजा गृहगो सोमस्य गच्छतम् अवावुवेतं दिगसे निरिष्यसि देवागुं यदेशि पथिभिः स्मृतेभिः यत्र गन्ति सुकृतो नापि दुष्कृतः तत्र देवस्य विदा दधातु यदस्य पारेर्जसः शुक्रं ज्योतिरजागता तन्नः परिषदति द्विषः अग्ने वैश्वानरस्वाहा यस्माद्भीषावासिष्ठाः ततो न अभयं दुःखी प्रजाभ्यस्तर्वाभ्यो मृडा नमो रुद्राय मेधुषे यस्माद्भीषाण्यशतः ततो न अभयं दुःखी प्रजाभ्यस्तर्वाभ्यो मृडा नमो रुद्राय मेधुषे उदुस्वदीक्षप्रतिदीक्षमादिशः नेमं यज्ञं गजमानं च रीरिषः सुवर्गे लोके गजमानकं हि देहि मान्नागस्य भिक्षे परमे व्योमन् अदुष्यखण्डाय वधुस्य वेशाः धृतप्रतीका वयुनानि वस्ते शास्त्रेऽप्यमाना महते गोभगाय सामेधिक्य गजमानाय कामान् शिवाच मे चक्माचैधि शोनाच मे सुरताचैधि ऊर्जस्वती च मे बृहस्पतिचैधि विषमोर्जं मे विन्वस्व ब्रह्मतेजो मे विन्वस्व क्षत्रमोजो मे विन्वस्व
आयुर्नाट्यं मे बिन्वस्व प्रजां वसून्मे बिन्वस्व अस्मिन् यज्ञ उपभूय इन्नु मे अविक्षोभाय परिधिं दधामि धत्ताधरुणोधरीजान् अग्निर्द्वेषाकुं सैनिकतोऽनुजाति विच्छिदग्निविधृतिभ्याकुं सपत्नान् जातान् भ्रातृजान् केचिदनिष्यमाणाः विशो इन्द्राभ्यां विषमां येनान् अहद्दस्तानामुत्तमोऽसानि देवाः विश्वगन्धेन दमाने अदातिं विश्वं पाप्मानममतिं दुर्मरायुं चैदन्ति देवी सुकृतस्थलोके धृती स्वविधृति प्राणान्मगिधारिगतं प्रजान्मगिधारिगतं वसून्मगिधारिगतम् अयं प्रस्तरबुधकश्च धर्ताप्यगाजानामुतानो जाजानाः तदाधारसमिधा विश्वरूपाः तस्मिन् सुच अध्यासादगामि आरोहपथो जुहुदेव जानान् यत्तरिषगप्रथमजाये पुराणाः हिरण्यपक्षाजिरा सम्भृताङ्गा महाशिमा सुकृताङ्गत्र लोकाः अवाहं बाध उपभृत सपत्नान् जातान् भ्रातृजान् एति जनिष्यमाणाः दोहै यज्ञो सुदुखामि वधेनो अहमुत्तरो भूजासम् अधरे मत्सपत्नाः यो मा वाचा मनसा दुर्मरायुः तुदारातीयादभिदासदग्ने इदमस्य चित्तमथनं ध्रुवाजाः अहमुत्तरो भूजासम् अधरे मत्सपत्नाः गुरुब्रह्मा गुरुविष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः गुरवे सर्वलोकानां विषये भवरत्नन्ते सर्वविद्यानां दक्षिणामूर्तये नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जलादयादक्षरण्यणदम्यान तस्मै श्रीगुरवे नमः श्रीकन्वकाध्यायनाथमहर्षिभ्यो नमः श्रीयाज्ञवल्क्यपरब्रह्मणे नमः श्रीरुद्रे नारायणस्वामिने नमः अनेकोटिप्रदक्षिणनमस्कारान् समर्पयामि मये गृह्णाम्यग्रे अग्निङ्गराय स्पोषाय सुप्रजास्ताय सुवीर्याय मामो देवताः सचन्ताम् अपां पृष्ठमासयोनिरग्नः समुद्रमपि तप्पिन्वामानं वर्धमानो महादपुष्करे दिवो मात्राजावरिम्ना प्रातस्व ब्रह्मा जज्ञानं प्रातमं पुरस्ताद्विषेमतसृजो वेन आवह सपुज्न्या उपमास्य विष्ठाः सतश्च योनिमसतश्च विवाह हिरण्यगर्भः समापत्तताग्रे भूतस्य जातपदरेक आसीत् तदा आधारपृथिवीद्यामुते मां कस्मै देवाय अभिजाविधेमान् द्रप्यश्च स्कन्दपृथिवीमुनद्यामिमञ्च योनिमनयश्च पूर्वाः समानयोनिमनो सञ्चरन्तं द्रप्सञ्जोहोम्यनो सप्तहोत्राः नमोऽस्तु सप्तेभ्यो ये के च पृथिवीमनो अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः या ईशा वो जातु धानानां ये वा वनस्पतिर्गिरणो ये वा आवटेरुसेरते तेभ्यः सर्पेभ्यो नमः ये वा मेरोचने दिवो ये वा सूर्यस्तरश्मिषो येषामप्सु सदस्कतं तेभ्यः सर्पेभ्यो नमः ऋणश्ववाजप्रदेतन्नवृत्ते याहिराजे मा वायुभेन दृश्येमनप्रसेतिं द्रोणानोऽस्थासिविद्या रक्षदत्तपिष्टैः तव भ्रमास आशयापातन्तनश्वतदृशता सोऽशोजानः तपोऽग्रश्यज्ञजक्वा आपतङ्गान् सन्तितो विसृज विश्वाकुल्काः प्रतिस्पशो विसृजतोर्णेतमोपवापाजुर्विशो अस्य अदब्धः यो नो दूरे अगसग्गसो यो अन्त्यग्नेमाकृष्टैर्व्यतिरदर्शेत् उदग्नेदट्टप्रत्यतानश्वान्यमित्रा ओषधास्तिग्महेत्
यो नो अरातिग्गसमिधानचक्रनेता सन्धक्षदसन्नदुष्कम् ऊर्ध्वभावप्रतिविद्याध्यस्मताविष्कणत्वदैव्यान्यग्ने अवस्थिरतानुहयातजो नां जामिमजामिं प्रमृणेः शत्रून् अग्नेष्ट्वा तेजसादयामि अग्निर्मोर्धातिपक्कपतिपृथिव्या अयम् अपाङ्गरेता अग्गसजन्वते इन्द्रः सत्तौ जातादयामि भुवो यज्ञश्चरजातश्च नेता यत्र आनयद्भिश्चता ते शिवाभिः दिविमूर्धानं ददशस्वरुषां जग्वामग्नेजकृषयां व्यवाहम् अभो अध्यग्नः समिधा जनानां प्रतिधेनमेवायते मुषासम् जक्वा एव प्रभजामुज्जिगाना प्रभानवशिश्रतेनाकमच्छ नमोऽस्तु सर्पेभ्यो ये के च पृथिवी मनो ये अन्तरिक्षे ये दिवितेभ्यः सर्पेभ्यो नमः या ईशावो जातु दानानां ये वा वनस्पते गेरणो ये वा आवटेषुसेरते तेभ्यः सर्पेभ्यो नमः ये वा मीरोचने दिवो ये वा सूर्यस्तरश्मिषु येषां सदस्कृतं तेभ्यः सर्पेभ्यो नमः कृणुष्ववाचप्रतितुण्णपृथ्वे याहिराजे मा वाविभेन त्रिष्वेमनुप्रसीतिं द्रोणानोस्थासि विद्या रक्षसस्तपिष्ठैः तव भ्रमास आसुयापातन्तनुष्पददृशतासोऽसूचानः तपोऽग्रश्यग्नजग्वा पतङ्गानसन्दितो विसृज विश्वागुल्काः प्रतिस्पशो विसृजतोर्णे तमोपवापायुर्विशो अस्यादब्धः यो नो दूरे अगसग्गसो यो अन्तग्नेमाकिष्ठे व्यतिरातदर्शयेत् उदग्नेदट्टप्रत्यातानश्वान्नमित्रा ओषधात्तिग्महेत् यो नो अरातिग्गसमिधानचक्रे नीता सन्दक्षदसन्नदुष्कम् ऊर्ध्वो भावप्रतिविद्याद्यस्मता विष्कोणश्वदैव्या अन्यग्ने अवस्थिरतानुहयातजो नां जामिमजामिं प्रमृणेः शत्रून् अग्नेष्ट्वा तेजसादयामि अग्निर्मोद्धातिपक्कपतिपृथिव्या अयम् अपाङ्गरेता अग्गसजन्वते इन्द्रः सत्तौ जातसादयामि भुवो यज्ञश्चरजातश्च नेता यत्र आनयद्भिश्चते शिवाभिः दिविमूर्धानं ददशस्वरुषां जग्वामग्नेजकृषे अव्यवाहम् ध्रुवासि धरुणास्त्रेता विश्वकर्मणा मात्वा समुद्रवद्वाते अन्मासो पर्णो व्याथमाना पृथिवीन्द्रग्गाः प्रजापादिष्ट्वा सादयत्तपां पृष्ठे सामुद्रयन् यचस्वते प्रदस्वते पृथिव्यासि भूरासि भूमिरस्य देतिरसि विश्वधाया विश्वस्य भुवानस्य धत्रि पृथिवीं यच्छ पृथिवीन्द्रग्गः पृथिवीं माहिग्गसीः विश्वस्मै प्राणाय अपानाय व्यानाय दानाय प्रतिष्ठाय चरित्राय अग्निष्ट्वापि पातुमक्या स्वस्त्याच्छद्दिषा सन्तामेन तया देवतायाङ्गरस्वध्रुवासीद काण्डात् प्रोहन्ते परोषपरुषस्परि एवानो दूर्वे प्रतानुसहस्रेण सतेन च या सतेन प्रतनोषि सहस्रेण विरोहासि तस्यास्ते देवीष्टके विधेम हविषा वयम् यास्ते अग्निसूर्यरुचोदिवामातन्वन्ते रश्मिभिः ताभिर्नो अद्य सर्वाभिरुचे जनायनस्कृधि यावो देवाः सूर्यरुचोगोस्वेषु यारुचाः इन्द्राग्नेताभिः सर्वाभिरुचन्नो दत्त बृहस्पते विराज्योतिरधारयस्वराज्योतिरधारयते प्रजापादिष्ट्वा साधयत पृष्ठे पृथिव्या ज्योतिष्मतीं विश्वस्मै प्राणाय अपानाय व्यानाय विश्वं ज्योतिर्यच्छ
द्यावा पृथिवी इमे वासन्तिकारुतो आभिकल्पमाना इन्द्रामिव देवा आभिसंवेशन्तु तया देवतायाङ्गरस्वध्रुवे सेदतम् अशाक्लाजतः मानातः स्वाराते सहस्वपृतनायतः सहस्रावीर्याजसामा जिन्वा सहस्वेमा अभिमाते सहस्वपृतनायतः सहस्रसर्वं पाप्मानग्रसः मानास्योषधे मधुवातारतायते मधुक्षरन्ति सिन्धावः माध्वेर्नः सन्तोषधीः मधुनक्तमतोषसो मधुमत्पात्ते वग्रजाः मधुज्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमाओ अस्तु सूर्याः माध्वीर्गावो भवन्तु नः अपाङ्गं वंसेदमात्वा सूर्यो पिता अप्सि माग्निर्वैश्वानरः अच्छन्नपत्रा प्रजानुपेक्षत्वानुत्वाव्याविष्टिश्चताम् क्रेन् समुद्रान् समासृपः स्वर्गानपां पतर्वृषभजिष्ठाकानाम् पुरीशं वसानः सुखतस्य लोके तत्रागच्छ यत्र पूर्वे परेताः महीद्यौ पृथिवी च न इमं यज्ञं मे मक्षताम् विवृतान्नो बरीमभिः विष्णो कर्माणि पश्यत यतो अव्रतानि पस्पसे इन्द्रश्च युज्यः सखा ध्रुवासि धरुणेतो यज्ञे प्रथममेभ्यो योनिभ्यो अधिजातवेदाः स गायत्र्या तृष्टुभानुष्टुभा च देवेभ्यो हव्यं वाहतो प्रजानन् इषे राजे रामस्तु सह सेद्युम्न ऊर्जे अपत्याय सम्भ्रालासिस्वरालासि सारस्वतोत्तोत्सौ प्रावताम् अग्ने यक्ष्वाह्ये तवा स्वासो देवसाधवाः अरं वहन्ति मन्यवे इक्ष्वाहि देवहूतमाौ अश्वाौ अग्नेरतिरिव निहोता पूर्वस्यादः सम्यक् श्रावन्ति सरितो नधेना अन्तर्हृता मनसा पूयमानाः गतस्य धारा अभिजाकसेमिरन्नयो वेदसो मध्ये अग्नेः ऋचेत्वा भासेत्वा ज्योतिषेत्वा अबोदितं विश्वस्य भुवनस्य वाजेनमग्नेर्वैश्वानरस्य च अग्निर्ज्योतिषाज्योतिष्मान् रुक्मो वर्चस वर्चस्वान् सहस्राजत्वा आदित्यं गर्भं पयसा समन्ति सहस्रश्च पृथिमां विश्वरूपं परे वृन्दिहरसमाभिमग्गस्थाः शतायुषं गृणयक्षीयमानः वातश्च ज्योतिं वरुणस्य नाभिमस्त्वं जज्ञानग्सारिरस्य मध्ये सुषुं नदीनाग्हरिमद्रे बुग्धमग्ने माहिग्से परमे व्योमन् अजस्रमिन्दो मरुषम्भोरण्यमग्निमेले पूर्वचित्यं नमोभिः सपर्वाभिर्ऋतुसकल्पमानो गां माहिग्सेरदितिं विराजम् वरोत्रेयं तुष्टुर्वरोरस्य रामिमभिं जज्ञानग्राज रजस्ता परस्मात् महेग्सा श्रीमसूरस्य मायामग्ने माहिग्से परमे व्योमन् यो अग्नेरग्नेरद्यजायतशोकात् पृथिव्या उत वा दिवस्परि येन प्रजा विश्वकर्मा जजानतमग्ने लप्परिते वृणक्तो चित्रं देवानामुदाकादनेकं चक्षुर्मित्रस्य वरोणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षग्सूर्य आत्मा जगतस्तस्तुटश्च इमं माहिग्सेद्युपादं पशुग्सहस्राक्षमेधायचीयमानः मयुं पशुं मेधमग्न्यजुरस्वते राजन्वानस्तन्वो निषेद मजुं ते सुकृच्छत यं दिष्णस्तन्ते सुकृच्छत मम माहिग्सीरेकाथपं पशुं कानिक्रतं वाजिनं वाजिनेषु गौरमारण्यमनो ते दिशामितेन चन्वानस्तन्वो निषेद गौरं ते सुकृच्छत यं दिष्णस्तन्ते सुकृच्छत हिमग्गसाश्रग् सतधारमुत्सं वित्स्यमानग्गदरस्य मध्ये घृतं दुगानामदेतिं जनायाग्ने माहिग्गसे परमे व्योमन् गभयमारण्यमनो ते दिशामितेन चन्वानस्तन्वो निषेद गभयं ते सुकृच्छत यं दिष्णस्तन्ते सुकृच्छत
इममोर्नायं वरो नस्य नाभ्यन्तचं पशूनां चतुष्पदां तष्टप्रजानां प्रथमं जनित्रमग्ने माहिग्से परमे व्योमन् उष्ट्रामारण्यमनुते दिशामितेन जन्वानस्तन्वो निषेद उष्ट्रं ते च कृच्छतयं दृष्टस्तन्ते च कृच्छतो अजोह्यग्नेरजानिष्ठसो काशो आपश्यज्जनितारमग्रे तेन देवा देवतामग्रामायज्ञस्तेन रोहामायनृपमेध्यासः सरभमारण्यमनोते दिशामितेन जन्वानस्तन्वो निषेद सरभं ते सुकृच्छतयं दृष्टस्तन्ते च कृच्छतो त्वय्याविष्टदासोऽनृगब्बाय शृणुते गिराः रक्षातोकमुतत्मना अपान्ते मन्दाधयाम्यपान्तोद्मन् साधयाम्यपान्त्वापत्वं साधयामि अपान्त्वा ज्योतिषितादयाम्यपान्त्वा जाने साधयामि अर्णवे त्वा सदाने साधयामि समुद्रे त्वा सदाने साधयामि सरिरे त्वा सदाने साधयामि अपान्त्वाक्षये साधयाम्यपान्त्वा सदेशि साधयामि अपान्त्वा सदाने साधयाम्यपान्त्वा सदस्थे साधयाम्यपान्त्वा योनौ साधयामि अपान्त्वा पुरेशे साधयाम्यपान्त्वा पातादि साधयामि गायत्रेण त्वाच्छन्दः साधयामि त्रेष्टोभेन त्वाच्छन्दः साधयामि जागतेन त्वाच्छन्दः साधयामि आनष्टभेन त्वाच्छन्दः साधयामि पाङ्क्तेन त्वाच्छन्दः साधयामि अयं पुरो भवत्तस्य प्राणो भो वायनो वसन्तप्राणायनः गायत्री वसन्ति गायत्री गायत्रं गायत्रादोपाग्सरोपाग्सोत्रिवृतो रथन्तरं वसिष्ठऋषिप्रजापादिगृहीतया त्वया अप्राणं गृह्णामि प्रजाभ्यः अयं दक्षिणा विश्वकर्मादस्य मनो वैश्वकर्मणं ग्रीष्मो मानसदृष्टुग्रैष्मे दृष्टुभस्वारग्स्वरादन्तर्यामो अन्तर्यामात् पञ्चदश पञ्चदशाद्बृगत् भरद्वाजऋषि प्रजापादिगृहीतया त्वया मनो गृह्णामि प्रजाभ्यः अयं पश्चाद्विश्वव्याचाश्च चक्षुर वैश्वव्यदधं वर्षाच्चाच्चुष्यो जगाते वार्षि जगत्याऋक्साममित्सामा शुक्रः सप्तदशाद्वैरूपम् यमदग्निर्षि प्रजापादिगृहीतया त्वया चक्षुर्गृह्णामि प्रजाभ्यः इदमुत्तरास्तस्य श्रोत्रगसौवं सरश्रौत्र्यानुष्टुप्सारति अनुष्टुपा ऐलमैलान् मन्ते मन्त्यनायकविघ्नसयेकविघ्नसाद्वैराजम् विश्वामित्रऋषि प्रजापादिगृहीतया त्वया श्रोत्रं गृह्णामि प्रजाभ्यः इयमुपरि मतिस्तस्यैवाङ्मात्य हेमन्तो वाच्य पङ्क्तिर्हैमन्ते पङ्क्ते निधनावन्निधनावत आग्रयण आग्रयणात्रेणवत्रयतृग्गसोत्रेणवत्रयतृग्गसाभ्याग्गसाक्वररैवते विश्वकर्मऋषि प्रजापादिगृहीतया त्वया वाचं गृह्णामि प्रजाभ्यः लोकं प्रणतास्येन्द्रं विश्वाः ध्रुवक्षेति ध्रुवयोनि ध्रुवासि ध्रुवं योनिमासेदसाधुजा उक्कस्य केतं प्रातमं जोषानाश्विनाद्धुर्योषादयतामि हत्वा कुलायिने घृतवाचे पुरन्दस्यो नेसेदसदाने पृथिव्याः अभित्वा रुद्रावसावो गृणन्ति मा ब्रह्मापेऽपि सौभागायास्विनाद्धुर्योषादयतामि हत्वा स्वैर्दक्षैर्दक्षामिते हसेददेवानाग्सुम्ने बृहतेरणाय पिते वैधि सूनवासुसेवा अश्वावेशा तन्वासं वेशस्वास्विनाद्धुर्योषादयतामि हत्वा पृथिव्या पुरेणमप्सप्सो नामतां त्वा विश्वे अभिगृह्णन्तु देवाः स्तोमावृष्टा गतवाते असेत प्रजापादस्मे द्रविनाजाजस्वास्विनाद्धुर्योषादयतामि हत्वा आदित्यास्त्वा पृष्ठे सादयाम्यन्तरिक्षस्य धद्रें विट्टं बाणें दिशामदेवत्रीं भुवानानाम् ऊर्मिन्द्रप्स अपामास विश्वकर्माधर्षेरस्विनाद्धुर्योषादयतामि हत्वा
शुक्रशुचिश्चग्रैष्मारतो अग्निरन्दश्लेषोऽसि कल्पेतां द्यावा पृथिवी कल्पन्तामापवोषदयः कल्पन्तामग्नयः पृथङ्मज्जैष्ट्याय संव्राताः ये अग्नयः समानसोऽन्तराद्यावा पृथिवी इमे ग्रैष्मारतो आभिकल्पमाना इन्द्राभिपदेवाभि संवेदन्तु तया देवतायाङ्गरस्त्वध्रुवसे दताम् सम्भूतं भूतं चित्रः केतुप्रभालाभां सम्भारे ज्योतिष्मातिस्तेजस्वानादपत्तिस्तपन्नभितपन् रोचनो रोचमानः शोभमानः कल्याणः। శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని. కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కదిసియున్నారు తమకమున పెండ్లికిని.
ఇంద్రస్య పాదేర్జసః శుక్రం జ్యోతిరజాగత తన్నః ప్రవిడదతి ద్విషः అగ్నే వైశ్వానరः స్వాహా తస్మాద్భీషావాసిష్ఠాः తతో న అభయం కృధి ప్రజాభ్యः సర్వాభ్యో మృడా నమో రుద్రాగమీషుషే తస్మాద్భీషాణ్యషదः తతో న అభయం కృధి ప్రజాభ్యः సర్వాభ్యో మృడా నమో రుద్రాగమీషుషే ఉదుశ్రుతిష్టప్రతిష్టమారిషः ఏమం యజ్ఞం యజమానం చరీరిషः వర్గే లోకే యజమానకం హి దేహి సన్నయేషిద్వజేషింజుపుష్పతే యస్మాద్భీషావే పిష్ఠాः సమాచిష్ఠాः సమజ్ఞాస్థాः తతో న అభయం దధి ప్రజాభ్యः సర్వాభ్యో మృడా నమో రుద్రాగమీషుషే ఇదమకः తస్మై నమః తస్మై స్వాహా నవావువేదం విగసే ఆశానాం త్వా విశ్వా ఆశాః యజ్ఞస్యాహేస్థరిద్విజౌ ఇంద్రాः క్రీచేతనశ్చ చ హుతశ్చ దృప్యతం అహుతస్య హుతశ్చ చ హుతశ్చ చ హుతశ్చ చ అహుతస్య హుతశ్చ చ ఇంద్రా అగ్నే అస్య సోమస్య ఏతం విపదం జుషేథాం మా యజమానం తమో విదత్ మర్త్యజోమో ఇమా ప్రజాః మాయస్వామమిమం పిబాత్ జగం శ్రేష్ఠాముభజం కృతాం పూర్ణాహుతిముత్తమాంజుహోతి సర్వం వై పూర్ణాహుతి సర్వమేవాప్నోతి అథో ఇయం వై పూర్ణాహుతి సత్యామేవ ప్రతిష్టతి నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణుర్ప్రచోదయాత్ స్వాహా మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్ స్వాహా. ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి, ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి, కన్నె నీ రాశి కూటమి గలిగిన రాశి. ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి, కన్నె నీ రాశి కూటమి గలిగిన రాశి. కుంభముల కొమ్మకును కుంభరాశి, చెలగు హరి మధ్యకును సింహరాశి. ఇన్ని రాసుల ఉనికి ఇంటి చెలువపు రాశి, కన్నె నీ రాశి కూటమి గలిగిన రాశి. చిన్ని మకరాంతపు పయ్యద చేడకు మకర రాశి, కన్నె పాయపు సతికి కన్నె రాశి. చిన్ని మకరాంతపు పయ్యద చేడకు మకర రాశి, కన్నె పాయపు సతికి కన్నె రాశి. వన్నె
పైడి తులదూగు వనితకు తులారాశి తిన్నని వాడి గోళ్ళ సతికి వృశ్చక రాశి ఇన్ని రాసుల ఉనికి ఇంతి చెలువపు రాశి కన్నెని రాశి కూటమి గలిగిన రాశి
ಓ